सर्वेभ्यः नमस्काराः। अद्यतनीय कक्षां प्रति सर्वेभ्यः सादरं स्वागतम्। अधुना वयम् आरम्भं कुर्मः कक्षायाः। मङ्गलश्लोकपुरस्सरं योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्यशिल्पनैपुणम्। सर्वेभ्यः श्रूयते इति भावयामि। श्रूयते वा? आं श्रूयते। अस्तु, इतः परं मातृश्रीः अनुवर्तिष्यति। हरि ओम्। सर्वेभ्यः नमस्काराः। श्रीगुरुभ्यो नमः। ह्यः अस्माभिः चत्वारि शृङ्गा त्रयो अस्य पादाः द्वे शीर्षे सप्तहस्तासः अस्य त्रिधा बद्धः वृषभः रोरवीति महादेवः महोदेवो मर्त्याम् आविवेश इति विषये पठितमासीत्। तत्र पङ्क्तिसमन्वयः कृतः आसीत्। तत्र इतोपि विषयाः सन्ति, तदद्य पश्यामः, पठामः। ह्यः एकः प्रश्नः पृष्टः आसीत् महोदयेन, नित्यः शब्दः कार्यः शब्दः इत्यत्र उदाहरणं किं भवति, उदाहरणं किम् इति तं प्रश्नं मनसि निधाय अग्रे गच्छामः। अद्य श्रूयते खलु? आम् महोदय। श्रूयते श्रूयते। प्रश्नाः सन्ति वा? अस्तु, न सन्ति इति मत्वा अग्रे गच्छामः। तत्र द्वे शीर्षे शब्दस्य शीर्षद्वयम् इत्युक्तम् आसीत्। नित्यः कार्यः इति नित्यः शब्दः कार्यः शब्दः इति उभयम् उक्तम् आसीत्। तत्र नित्यः शब्दः कः इत्युक्तौ स्फोटात्मकः यः शब्दः वर्तते सः नित्यः, लोके यः अस्माभिः प्रयुज्यते शब्दः सः कार्यः इत्युक्तौ यः उत्पद्य नाशं गच्छति सः शब्दः कार्यः इत्युक्तम् आसीत्। तत्र तर्हि स्फोटात्मकः शब्दः कः, तस्य स्वरूपं किम् इति चेत् वाक् चतुर्धा विभक्ता, परा, पश्यन्ति, मध्यमा, वैखरी इति। तत्र प्रत्येकं पश्यामः। परा इत्युक्तौ का, मध्यमा, वैखरी इत्येवं। तत्र त्रिष्वपि चतुर्ष्वपि वाक्त्रयं यद्वर्तते तत् श्रोतुम् अस्माभिः कर्णाभ्यां श्रोतुं न शक्यते। तादृशं वाक्त्रयं किम् इत्युक्तौ परा, पश्यन्ति, मध्यमा इति। वैखरी इति या वाक् वर्तते सा एव अस्माभिः श्रोतुं शक्यते लोके। अन्यत्रयं श्रोतुं नैव शक्यते। कुतः न शक्यते इत्युक्तौ तत्र परावाग् इत्युक्तौ मूलाधारस्य इत्युक्तौ मूलाधारे कश्चन शब्दः मया इदानीम् उच्चारणीयः इति यदा मनसि निश्चयः क्रियते तदैव मूलाधारे कश्चन संस्कारः जायते। स्पन्दरूपः सः, स्पन्दशून्यः सः इत्युक्तौ क्रियाशून्यः एकः संस्कारः मूलाधारे उत्पद्यते। ये केऽपि वर्णाः अथवा शब्दाः अस्माभिः उच्चार्यन्ते ते सर्वेपि शब्दाः मूलाधारादेव आयान्ति। तत्र संस्कारानन्तरम् एव शब्दाः उत्पद्यन्ते इति कृत्वा तत्र यः संस्कारः जायते मूलाधारे, पवनसंस्कारः इत्युक्तौ वायुसंस्कारः, शब्दस्य उच्चारणार्थं वायुः एव तत्र प्रधानः। तत्र यः मूलाधारे यः वायुसंस्कारः जायते तस्य परावाक् इत्युच्यते।
मूलाधारे यः संस्कारः जायते तस्य परावाक् इत्युच्यते। मूलाधारे संस्कृतः यः वायुः सः नाभिप्रदेशम् आयाति। नाभिप्रदेशम् आगत्य तत्र वायुना कश्चन किञ्चित् अभिव्यज्यते तत्र। तत्तु तत्तु केवलं मनोगोचरं भवति, न तु शब्दगोचर इत्युक्तौ श्रोत्रेन्द्रियग्राह्यं न भवति। नाभिप्रदेशे यः वायुः संस्कृतः वायुः तत्र या क्रिया जायते तत्तु मनोगोचरं भवति, न तु श्रवणेन्द्रियगोचरम्। एवं मूलाधारे संस्कृतः वायुः यदा नाभिप्रदेशम् आयाति तत्र या चेष्टा अथवा तत्र स्पन्दशून्या या क्रिया जायते नाभिप्रदेशे वायुना या क्रिया जायते तस्य सा वाक् मध्यमा वाक् इत्युच्यते। एवं पश्यन्ति क्षम्यतां, सा वाक् पश्यन्ति इत्युच्यते। मूलाधारे संस्कृतः वायुः यदा नाभिपर्यन्तम् आगच्छति तत्र अभिव्यक्तः वायुना अभिव्यक्तः मनोगोचरी या वाक् सा पश्यन्ति इत्युच्यते। तत् कैः ज्ञातुं शक्यते इत्युक्तौ सामान्यैः अस्माभिः ज्ञातुं न शक्यते। ये योगिनः सन्ति तैः इत्युक्तौ सविकल्पक निर्विकल्पक इत्यादि विषयाः यैः योगिभिः ज्ञायते समाधिस्थितौ तैः सा वाक् तस्याः वाचः बोधः तेभ्यः भवति, न तु सामान्येभ्यः। सा पश्यन्ति इत्युच्यते। एवं मूलाधारे संस्कृतः वायुः नाभिप्रदेशम् आगत्य ततः यदा हृदयमायाति हृदयमागत्य तत्र पुनः वायुना अभिव्यक्ता भवति। सा वाक् मध्यमा इत्युच्यते। इयमपि वाक् श्रोत्रेन्द्रियग्राह्या न भवति। एताः तिस्रः वाचः याः सन्ति ताः एव नित्याः शब्दाः इत्युच्यन्ते। ते तावत् नित्यः शब्दः श्रोत्रेन्द्रियग्राह्यः न भवति, अतः तस्य इदम् उदाहरणम् इति वक्तुं न शक्यते। एवं नाभिप्रदेशात् प्रधानतया नित्यः शब्दः कः इत्युक्तौ यः मूलाधारे वायुचेष्टया या वाक् उत्पद्यते सा एव परावाक् एव नित्यः इत्युच्यते। शब्दं ब्रह्म इति अस्माभिः श्रूयते खलु। सा इत्युक्तौ मूलाधारे उत्पन्नः शब्दः एव ब्रह्म इत्युच्यते। परावागेव ब्रह्म इत्युच्यते। एवं मूलाधारे वायुना प्रेरितः तत्र उत्पद्यमाना वाक् परा, ततः नाभिप्रदेशम् आगत्य तत्र वायुना संस्कारः यः प्राप्यते वायुः सा पश्यन्ति, ततः हृदयप्रदेशम् आगत्य तत्र वायुसंस्कारः यः जायते सा वाक् मध्यमा इत्युच्यते। ततः मूला हृदयप्रदेशे संस्कृतः वायुना संस्कृतः आस्यपर्यन्तम् आयाति। आस्यमागत्य ततः मूर्धादिस्थानेषु वर्णादयः ये उत्पद्यन्ते ते यः शब्दः उत्पद्यते, या वाक् उत्पद्यते तस्याः वैखरी इति नाम। सा वैखरी श्रवणेन्द्रियग्राह्या भवति। यः अवैयाकरणः सः इमामेकां वाचं जानाति, न तु पश्यन्ति परा पश्यन्ति मध्यमा इति या वाक् वर्तते इति याः वाचः वर्तन्ते तान् यः अवैयाकरणः सः तु अवश्यं ज्ञातुं न शक्नोति। यः वैयाकरणः सः एव ज्ञातुं शक्नोति इत्यर्थः। एते वाचः त्रिषु स्थानेषु बद्धाः। कुत्र? उरसि, कण्ठे, शिरसि इत्यर्थः। अवगतं वा? हरि ओम्। पुनरेकवारं वदन्तु महोदय। कुत्र प्रश्नः अस्ति? किं वक्तव्यम् इत्युक्तौ किमपि नावगतं चेत् इतोपि एकवारं वदामि। अत्र शिरसि चत्वारि तत्र वाक् नित्यः शब्दः कः इति ह्यः प्रश्नः पृष्टः आसीत्।
कः नित्यः शब्दः? नित्या वाक् का इति चेत् परा याक् वर्तते सा वाक् नित्या वाक्। तर्हि परा नाम का इत्युक्तौ तत्र मूलाधारे अस्माकं शरीरे मूलाधारः इति किञ्चित् स्थानं वर्तते। ततः शब्दाः उत्पद्यन्ते। ततः शब्दाः उत्पद्यन्ते इति अस्माभिः सामान्यैः ज्ञातुं न शक्यते। अस्माभिः कण्ठात् शब्दाः उत्पद्यन्ते इति केवलं ज्ञातुं शक्यते। ये योगिनः सन्ति ते तु अवश्यं ज्ञातुं शक्नुवन्ति कुतः वाचः उत्पत्तिर्भवति इति। मूलाधारे या वाक् उत्पद्यते, वायुसंस्कारेण यः शब्दः उत्पद्यते तस्य परा इति नाम। ततः शब्दः तत्र उत्पन्नः शब्दः वायुना प्रेरितः नाभिप्रदेशम् आगत्य तत्र पुनः नाभिसंस्कारः वायुना तत्र पुनः संस्कारः जायते। सा वाक् पश्यन्ति इत्युच्यते। तत्र संस्कृतः शब्दः पुनः हृदयप्रदेशम् आगत्य तत्र वायुना पुनः प्रेरितो भवति। सा वाक् किमित्युच्यते इत्युक्तौ मध्यमा इत्युच्यते। ततः किं मुखं प्रत्यायाति। तत् हृदये संस्कृतः यः शब्दः सः कण्ठादिप्रदेशम् आगत्य वर्णः ततः उत्पद्यते। तां वैखरी इति वदामः। येषु परायाक् वर्तते, मूलाधारे उत्पन्नः यः शब्दः वर्तते सः एव शब्दब्रह्म इत्यनेन कथ्यते। सा वागेव नित्या, तत्र उत्पन्नः यः शब्दः वर्तते सः एव नित्यः इत्यर्थः। अवगतं वा? महोदय धन्यवादः। आम् भगिनि, बहु स्पष्टमस्ति। आम्, स्पष्टं खलु? सम्यक्, स्पष्टं। भगिनि, एकः प्रश्नः अस्ति। तर्हि ये मूलाधारे तत्र द्रष्टुं शक्नुवन्ति ते द्रष्टारः किं वेदानां इति वक्तुं शक्यते किम्? सम्यक्, वेदानां द्रष्टारः, अपि च ये योगिनः सन्ति समाधिस्थितौ भवन्ति खलु, आम्, ते ज्ञातुं शक्नुवन्ति अवश्यम्। अस्तु, एवम् ईदृश अनहद शब्दं न स्पष्टं न श्रूयते भगिनि। हरि उत्तमं भगिनि, बहु सम्यक्, धन्यवादः। धन्यवादः। कैश्चित् किमपि उच्यमानमिति भाति, परन्तु न अवगम्यते। अस्तु, अग्रे गच्छामः। एवं वाक् चतुर्धा वर्तते। परा, पश्यन्ति, मध्यमा, वैखरी इति। या वैखरी वर्तते सा एव श्रवणयोग्या भवति। एवं वाक्षु विभागचतुष्टयं वर्तते इति यः वैयाकरणः सः एव ज्ञातुं शक्नोति। यः अवैयाकरणः स तु केवलं वैखरीं जानाति, अन्याः वाचः ये सन्ति तान् न जानाति इत्यर्थः। अत्र वृषभः ईदृशः शब्दः एव वृषभः इत्युच्यते। वर्षणात् वृषभः इति। किं वर्षति इत्युक्तौ कामान् वर्षति। यदभीप्सितं तस्य वर्षणं करोति इत्यर्थः। किम् अभीप्सितम् अस्माकम् इत्युक्तौ स्वर्गादिकम् अभीप्सितं। तादृशस्वर्गः शब्दज्ञानेनैव प्राप्यते इति कृत्वा शब्दः अपि वृषभः भवति। शब्दः अपि वृषभः भवति इत्यर्थः। एवं वर्षणात् वृषभः सः रोरवीति। किं करोति? रुशब्दे इति धातुः, तत्र रु इति धातुः तस्य शब्दकर्म इत्यर्थः। शब्दं करोति इत्यर्थः। वृषभः शब्दं करोति। वृषभः इत्युक्तौ महादेवः इत्यर्थः। अत्र
वृषभः इत्यनेन शब्दः स्वीकृतः। एवं शब्दज्ञानेन स्वर्गः प्राप्यते इति कृत्वा वर्षणात् कामादिवर्षणात् वृषभः इति तदेव उक्तम्। इतोपि एकवारम् अहं मूलं पठामि। चत्वारि शृङ्गा त्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासः अस्य त्रिधा बद्धः वृषभः रोरवीति महोदेवो मर्त्याम् आविवेश। चत्वारि शृङ्गाणि इदं ह्यः उक्तमासीत्। पदजातानि नाम आख्यात उपसर्गनिपाताश्च। त्रयः अस्य पादाः त्रयः कालाः भूतभविष्यद्वर्तमानाः द्वे शीर्षे द्वौ शब्दात्मानौ नित्यः कार्यश्च सप्तहस्तासः अस्य सप्तविभक्तयः त्रिधा बद्धः त्रिषु स्थानेषु बद्धः उरसि कंठे शिरसीति वृषभो वर्षणात् रोरवीति शब्दं करोति इत्यर्थः। कुत एतत् इदं कुतः उच्यते इति चेत् रौति शब्दकर्म ऋशब्दे इति धातोः ऋशब्दे इति धातुः रोरवीति इत्यत्र तस्य कः अर्थः इत्युक्तौ शब्दकर्म इत्यर्थः। यः महादेवः वर्तते सः मर्त्याम् आविवेश। अपि च महादेवः कः इत्युक्तौ प्रकृते शब्दः एव महादेवः। मर्त्याः इत्युक्तौ मरणधर्मवन्तः ये मनुष्याः ते एव मर्त्याः। तादृशान् मर्त्यान् महादेवः आविवेश सृष्टवान् इत्यर्थः। इत्युक्तौ ये मरणधर्मयुक्ताः मनुष्याः तान् सृष्टवान्। तत्र महादेवः इत्युक्तौ प्रकृते शब्दः। तादृशशब्दज्ञानवन्तः वयं भवेम इत्यध्येयं व्याकरणम् इत्युच्यते। तदेव उक्तं महता देवेन नः साम्यम् नः इत्युक्तौ अस्माकम् इत्यर्थः। नः साम्यं यथा स्यात् इत्यध्येयं व्याकरणम् इत्युक्तम्। अवगतम्? पङ्क्त्यर्थः अवगतः खलु? हरि ओम्। आम् श्रूयते? श्रूयते। हा अस्तु। प्रदीपः चत्वारि इति शब्दस्य वृषभेन निरूपणम्। वृषभः इत्युक्तौ शब्दः इत्यर्थः। त्रयः कालाः इति लडादिविषयाः। व्याकरणे कालत्रयं कैः निरूप्यते इत्युक्तौ लकारादिभिः। वर्तमाने लट् भविष्यति लृट् इति एवम्। अतः लडादिविषयाः। नित्यः कार्यश्चेति व्यङ्ग्यव्यञ्जकभेदेन। व्यङ्ग्यः अर्थः व्यङ्ग्यः शब्दः व्यञ्जकः व्यङ्ग्यः शब्दः व्यञ्जकः अर्थः। हा भगिनि। नैव भगिनि नैव चिन्ता नास्ति। सप्तविभक्तयः सुप् इत्यर्थः। केचित् तु तत्र केचित् किं वदन्ति इत्युक्तौ सप्त इत्यनेन विभक्तीनां ग्रहणं यदि क्रियते तर्हि तिङाम् अन्तर्भावः न भवति खलु। तर्हि किं कुर्मः इति चेत् सप्त इत्यनेन सप्तकारकाणि उच्यन्ते। कारकाणां ग्रहणं यदा सप्तकारकाणि यदा भवन्ति तदा तु तिङः अपि तत्र अन्तर्भवन्ति इति कृत्वा केचित् सप्त इत्यनेन कारकाणां ग्रहणं कुर्वन्ति। तर्हि कारकाणि तावत् षडेव। सप्त इत्यनेन तेषां ग्रहणं कथम् इत्युक्तौ शेषः यः वर्तते सः अपि कारकत्वेन गृहीत्वा उच्यते। तदेव उक्तम्। केचित् तु तिङाम् अपरिग्रहप्रसङ्गात् सह शेषेण सप्तकारकाणि विभक्तिशब्दाभिधेयानि इति व्याचक्षते। वर्षणादिति कामानां ज्ञानपूर्वक अनुष्ठान फलत्वात् महेति परेण ब्रह्मेण इत्यर्थः।
महता देवेन इत्यत्र केन इत्युक्तौ ब्रह्मणा नः साम्यं स्यात् इत्यध्येयं व्याकरणम् इत्युच्यते। स्पष्टम्? हरि ओम्। स्पष्टं स्पष्टम्। आम्। अत्र अग्रे अपरः कश्चन एवं ब्रह्माणमेव अपरं मन्त्रं गृहीत्वा तत्र समन्वयं करोति। तदुच्यते चत्वारि वाक् परिमिता पदानि तानि विदुः ब्राह्मणा ये मनीषिणः गुहा त्रीणि निहिता नेङ्गयन्ति तुरीयं वाचः मनुष्याः वदन्ति इति। तत्र ब्राह्मणाः ये मनीषिणः ते ते परिमिता वाक् पदानि तानि विदुः। चत्वारि वाक् परिमिता पदानि यानि सन्ति तानि ब्राह्मणाः ये मनीषिणः ते एव विदुः इति। ये ब्राह्मणाः इत्युक्तौ प्रकृते वैयाकरणः ज्ञानवन्तः ये ते इत्यर्थः। ज्ञानवन्तः ये मनीषिणः ते एव वाक् चतुर्धा इति जानन्ति नान्ये इत्यर्थः। गुहा इत्युक्तौ प्रकृते अज्ञानम् इत्यर्थः। अज्ञानं नाम प्रकृते अवैयाकरणः। गुहायां त्रीणि तिस्रः वाचः गुहायां निहिताः। ताः न ज्ञातुं शक्नुवन्ति अवैयाकरणः अज्ञानिनः इत्यर्थः। गुहायां ये सन्ति इत्युक्तौ ये अज्ञानिनः अन्धकारे ये सन्ति ते परापश्यन्ति मध्यमां न ज्ञातुं शक्नुवन्ति। तुरीयं वाचः मनुष्याः जानन्ति। तुरीयम् इत्युक्तौ वैखरी या वर्तते तां सर्वेपि जानन्ति ज्ञातुं शक्नुवन्ति इत्यर्थः। अत्र चत्वारि वाक् परिमिता पदानि इत्यत्र चत्वारि पदजातानि यानि सन्ति। अत्र चत्वारि वाक् इत्यनेन परापश्यन्ति मध्यमापि स्वीकर्तुं शक्यते। नाम आख्यात उपसर्ग निपाताः अपि स्वीकर्तुं शक्यन्ते। एवं नाम आख्यात उपसर्ग निपातादिषु ईषदिव ज्ञानवन्तः सम्पूर्णं ज्ञानं तेभ्यः न वर्तते। एवं परापश्यन्ति मध्यमा वैखरी इति स्वीक्रियते चेत् वैखरीं केवलं जानन्ति, परापश्यन्ति मध्यमां न जानन्ति इत्यर्थः। चत्वारि वाक् परिमिता पदानि चत्वारि पदजातानि नाम आख्यात उपसर्ग निपाताश्च तानि विदुः ब्राह्मणाः ये मनीषिणः। मनीषिणः इत्युक्तौ मनसः ईषिणः मनीषिणः। गुहा त्रीणि निहिता नेङ्गयन्ति। गुहायां त्रीणि निहितानि नेङ्गयन्ति न चेष्टन्ति न निमिषन्ति इत्यर्थः। तुरीयं वाचः मनुष्याः वदन्ति। तुरीयं वा एतद्वाचः यन्मनुष्येषु वर्तते इति। चतुर्थं तुरीयम् इत्यस्य चतुर्थम् इत्यर्थः। चत्वारि इत्यर्थः। तावदेव जानन्ति अन्यन् न जानन्ति इत्यर्थः। अवगतम्? आम्। एकः प्रश्नः। हाँ महोदय। अर्थरूपं श्रोत्रेन्द्रियग्राह्य एवं सत्यं। परन्तु ध्यान अवस्थायां तुरीय अवस्था इति वदामः चेत् तत् भिन्नावस्था इति, तत् ऊर्ध्वस्थ अवस्था इति। किं? हरि ओम्। इदानीं श्रूयते, वदन्तु। ध्यानविषये यत् वर्णनम् अस्ति तत्र तुरीय अवस्था इति काचित् अवस्था अस्ति। सा अवस्था तुर्यम् इत्युक्तौ अन्तिमम् इत्यर्थः। अन्तिमं प्राप्यं यद्वर्तते तत् तुरीयम् इति ध्यानावस्थायाम् उच्यते। प्रकृते तु चतुर्षु तुरीयम् इत्यस्य प्रकृतेपि अन्तिमम् इत्येव अर्थः। अन्तिमं किम् इत्युक्तौ चतुर्थम् इति वर्णितं भाष्यकारैः। अत्रापि तुरीयम् इत्यस्य अन्तिमम् इत्येव अर्थः।
अवगतं वा महोदय? स्पष्टं स्पष्टम्। आम्, इत्युक्तौ तुरीयमित्यस्य चतुर्थमिति नार्थः, तुरीयमित्यस्य अन्तिमम् इत्यर्थः। प्रकृते तुरीयं किम् इत्युक्तौ चतुर्थम् इति। अवगतम्? हरि ओम्। स्पष्टम्। आम्। आम् श्रूयते वा भगिनि? हरि ओम्। हरि हा, ओम्। इदानीं श्रूयमाणं महोदय, श्रूयते। अस्तु, स्पष्टं भगिनि। चत्वारि इति, चत्वारि इत्यनेन एकदेशेन सदृशेन वाक्यान्तरमपि सूच्यते इत्याह अपर आह इति। चत्वारि इत्यनेन इत्युक्तौ अपरमपि अपरोऽपि मन्त्रः अत्र अपरस्यापि मन्त्रस्य अत्र समन्वयः भवति इति उच्यते इति। परिमितानि इति, तत्र परिमितानि, चत्वारि वाक् परिमितानि इति पदं प्रयुक्तं। तस्य पदस्य तत्र व्युत्पत्तिः कथम् इति उच्यते। तत्र परिमित शब्दात् जस् प्रत्ययः, जसः स्थाने शि इत्यादेशः, ततः परिमितानि इति कथम् इति चेत् शि स्थाने तत्र नपुंसकलिङ्गे अयं शब्दः प्रयुक्तः इति कृत्वा जसः स्थाने आदौ जसः शि इत्यनेन शि आदेशः क्रियते। शि इत्यत्र इकारः शिष्टः, नपुंसकस्य झलचः इत्यनेन नुमागमः क्रियते। नुम् मित् इति कृत्वा अन्त्यः यः अच् तस्मात् पूर्वं मित् नुम् विधीयते। एवं परिमित नुम् इ इति स्थिते परिमित सर्वनामस्थाने चासंबुद्धौ इत्यनेन नान्तस्य उपधायाः दीर्घः सर्वनामस्थाने परे। प्रकृते नकारान्तं परिमितन् इति नान्तं, तत्र उपधा संज्ञा वर्तते तकारोत्तरवर्ती अकारस्य, तस्य दीर्घः, दीर्घे कृते परिमिता न इति जातं। तत्र शेष छन्दसि इत्यनेन छन्दसि विषये इत्युक्तौ वेदे इकारस्य लोपः, शेः लोपः विधीयते। शीकः इत्युक्तौ इकारः शिः, तस्य लोपः विधीयते। लोपे कृते नलोपः प्रातिपदिकान्तस्य इत्यनेन नकारलोपे कृते परिमिता इति पदं सिद्धम्। स्पष्टं वा? हरि ओम्। आम्। तदेव उक्तमत्र। शेषछन्दसि बहुलम् इति शेः लोपे परिमिता इति भवति इति। परिमितानि इत्युक्तौ परिच्छिन्नानि, इत्युक्तौ एतावदेव इति परिच्छिन्नं, चत्वारि वाचः इति परिच्छिन्नम् इत्यर्थः। एतावन्येव, एतावन्ति एव इत्यर्थः। मनीषी शब्दः, मनीषी इति शब्दः, तत्र मनीषी इति शब्दः कथं साधु इति, तस्य साधुत्वं कथम् इति इदानीं विचार्यते। कुतः इति चेत् मनीषिन् इति शब्दः, मनीषिन् इति शब्दः इति कृत्वा चत्वारि वाक् परिमिता पदानि मनीषिणः इति वर्तते। तस्य व्युत्पत्तिः कथं, धात्वादिकं कथम् इति चेत् तत्र पृषोदरादित्वात्, पृषोदरादिगणे मनीषी इति शब्दः पठितः इति कृत्वा पृषोदरादित्वात् तस्य साधु, सः शब्दः साधुः इत्युच्यते। कथं मनीषिणः एव विन्दन्ति इत्याह गुहेति, अज्ञानमेव गुहा तस्याम् इत्यर्थः। सुपां सुलुक् इति सप्तम्याः लुक्, व्याकरणप्रदीपेन तु तानि न प्रकाशन्ते। तत्र चतुर्णां पदजातानाम् एकैकस्य चतुर्थं भागं मनुष्याः अवैयाकरणः वदन्ति। इत्युक्तौ चतुर्थी या वाक्
तां यः अवैयाकरणः सः एव जानाति, यः वैयाकरणः सः तु सर्वं जानाति इत्यर्थः। नेङ्गयन्ति इति अस्यैव व्याख्यानं न चेष्टन्ते न निमिषन्ति इति नेङ्गयन्ति इत्यस्यैव मूले व्याख्यानं कृतम् इत्यर्थः। प्रदीपम् इतोपि एकवारं श्वः पश्यामः। अस्तु, अत्र अवगतं खलु? अवगतम्। आम्। अस्तु, तर्हि अत्र समापयामः। अस्तु अस्तु, प्रायः सर्वेभ्यः अवगतम् इति भावयामः। यदि प्रश्नाः सन्ति चेत् एकवारं पुनरावर्तनं कृत्वा गच्छामः, येन च अग्रिमकक्षासु प्रश्नानाम् आवलिः कर्तुं शक्यते। पुनश्च ह्यः कार्यव्यस्ताः आसम् इति कृत्वा रेकार्डिङ्ग् प्रायः न प्रेषितम्। अद्य द्वयमपि प्रेष्यते, अद्यतनीयं ह्यस्तनीयं च। वयम् अत्र समापयामः। मङ्गलश्लोकपुरस्सरम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म जन्मबन्धाय साविद्याय विमुक्तये आयासाय अपरं कर्म विद्यान्यशिल्पनैपुण्यम्। सर्वेभ्यः धन्यवादाः। राम राम च। अनेके धन्यवादाः। धन्यवादः। धन्यवादाः। धन्यवादः महोदय। धन्यवादः।